दौर्बल्यन्यायेन कृष्ण महाभाग परदौर्बल्यन्यायेन तात्पर्यलिंगे तात्पर्यलिंगात् श्रुतिलिंगस्य बलवत्तरं सिद्ध्यति। और केषाञ्चित् श्रुतीनाम् उदाहरणम् अत्र यत् प्रोक्तं तत्रापि उभयोः एकस्मिन्नेव अंशे तात्पर्यलिंगस्य संगतिः सिद्ध्यति। न च कर्मणो बोधसाधनत्वे अत्र तपसा नाशकेन यस्य एते 40 संस्कारा इत्यस्य विचारः जातः। स्वातंत्र्य विधिः सौत्रामणि बृहस्पति सवादे यस्यापि विचारः जातः। ननु अत्र श्रुतिः तावदनुष्ठेयानि कर्माणि इति यावत्तु सर्वत्र सामान्यम्। अतो यावत् उत्पद्यते ज्ञानं तावत् अनुष्ठेयानि कर्माणि। तावदित्यनेन पश्चात् कर्म प्रहाणं सर्वकर्मणां प्रहाणं तु इहापि यथावत् विद्यते। किन्तु यावत् ज्ञानं नोत्पद्यते तावत् कर्मणाम् अनुष्ठेयत्वम् अनिवार्यम्। अत्र आशंक्यते ननु विविदिशन्ति इति श्रवणात् कर्मणां ज्ञानेच्छा समुदयपर्यन्तम् अनुष्ठानम् इति चेत् यज्ञेन तपसा नाशकेन तमेतं वेदानुवचनेन विज्ञाय ब्राह्मणा विविदिशन्ति। अत्र विविदिशन्ति इति पदे श्रवणात् कर्मणां ज्ञानेच्छा समुदय पर्यन्तम् अनुष्ठानम्। ज्ञानस्य इच्छा विविदिशा भवति। विविदिशा किं? विविदिशा ज्ञातुमिच्छा। विदिलिरि इत्यस्मिन् सन् प्रत्यये कृते सति विविदिशा भवति ज्ञातुम् इच्छा। तो यावत् ज्ञानेच्छा समुदयति तावत् कर्मणाम् अनुष्ठानं विधीयते, न तु यावत् ज्ञानम् उदयति। तत्र ज्ञान जिज्ञासा ज्ञानं विविदिशा इत्यनयोर्भेदः वादी आशंकते चेत् इति चेत् न सारमेतत् इच्छाया अपुरुषार्थत्वात्। तो इच्छा स्वातंत्र्येण न भवति, पुरुषार्थे प्रेरकत्वं भवति। इच्छायाः प्रेरकत्वं भवति, प्रवृत्तिनिवृत्तिहेतुः भवति इच्छा प्रवृत्तिहेतुः, किन्तु स्वातंत्र्येण इच्छाया पुरुषार्थत्वं न मन्यते। अत्र शंका, ममापि शंका वर्तते स्वामीजी। इच्छा प्रेरणया इच्छा भवति पक्षं तु अस्ति, किन्तु स्वात्मपि इच्छा प्रकटीकरोति न। अहं ब्रह्मसूत्रं पठितुम् इच्छामि, तत्र प्रेरकत्वं अपेक्षा नास्ति। इच्छाया प्रेरकत्वम् एव तावत् भवति। अध्ययनं ज्ञानं वा ज्ञानं पुरुषार्थः, प्रेरकत्वं स्वयमेव इच्छा अपि प्रकटीकरोति। न, इच्छायाः स्वातन्त्र्यं पुरुषार्थत्वं न भवति। तत्र अग्रे वक्ष्यति। सम्पूर्णं वाक्यं पठ्यताम्। ननु इत्यस्य ननु न तु तत्सम्भवति, तन्न सम्भवति स्वतः पुरुषार्थत्वरहितया। शिवार्गमणि श्रूयताम्। भवता यत् जिज्ञासितं तस्यैव विस्तरः अत्र भवति। स्वतः पुरुषार्थरहिताया इच्छायाः तत्फल इच्छाया अर्थनीयत्वं वक्तव्यम्। इच्छायाः स्वतः पुरुषार्थत्वरहिताया स्वतः इच्छा पुरुषार्थः न भवति। तत्फल इच्छया अर्थनीयत्वं न वक्तव्यम्। न तु तत्सम्भवति। इच्छायाः तत्फल इच्छया अर्थनीयत्वं न भवति। मे इच्छा स्यात् इति न कस्यापि इच्छा भवति। इच्छा एव इच्छा तावत्। न तु तत्सम्भवति। अत्र शुभेच्छा इति अत्र यद्भवति, ज्ञानस्य सप्तभूमिकासु प्रथमा भूमिका शुभेच्छा भवति। शुभेच्छा, सुविचारणा और किं शुभेच्छा, सुविचारणा, असंसक्तिः, शुभेच्छा, सुविचारणा, तनुमानसा, असंसक्तिः, पदार्थाभाविनी,
पदार्थभाविनी गाढ़ सुषुप्ति ही तुरीयगा ज्ञानस्य पंचभूतासु प्रथमा भवति शुभेच्छा। तत्र शुभेच्छायाः अपि स्वातन्त्र्येण पुरुषार्थत्वं नास्ति। कथं? सुविचारणायां समर्पकत्वं। सुविचारणायाः अपि स्वातन्त्र्येण पुरुषार्थत्वं नास्ति। तनुमानसा भूमिकायां समर्पकत्वात्। तो अन्यस्मिन् समर्पकत्वात् एव एतेषाम् अन्तिमे तुरीयगा इत्यस्मिन् पर्यवसये तुरीयगाया भूमिका भवति पुरुषार्थत्वं। तो ये यत् इच्छायाः यानि इच्छासमुदयपर्यन्तम् अनुष्ठानम् इति अत्र न स्वीकृतम्। न तु तत्सम्भवति श्रवणादिप्रवृत्तिद्वारा विविदिषाफलभूतायां विद्यायाम् इच्छासत्वे विविदिषायाः सिद्धत्वात्। श्रवणादिप्रवृत्तिद्वारा विद्यायां विविदिषायाः फलम् इच्छा भवति। विद्यायां तत्र इच्छासत्वे विविदिषायाः सिद्धत्वात् श्रवणादिप्रवृत्तिद्वारा शुश्रूषा भवति। श्रवणादिप्रवृत्तिद्वारा विविदिषा फलभूतं यस्याः तादृशायां विद्यायाम् इच्छासत्वे विविदिषा सिद्ध्यति। तदसत्वे फलेच्छा विरहात्। तत्र इच्छा स्वातन्त्र्येण पुरुषार्थः न भवति इति एतावता अस्य प्रतिज्ञा सिद्धान्तिनः प्रतिज्ञा वर्तते। कथं तर्हि बुभुक्षा प्रतिबन्धक धातु वैषम्यः तन्मूल दुरित निवृत्ति द्वारा तत्सिद्ध्यर्थानि वैद्य कर्म विपाक शास्त्रोक्तानि अनुष्ठीयन्ते न भोजन इच्छा सिद्ध्यर्थानि तानि। तत्र फलेच्छा विरहादिति यत्पुक्तं तत्र बुभुक्षा प्रतिबन्धक धातु वैषम्य। कदाचित् मंदाग्नि इत्यस्मिन् बुभुक्षायाः प्रतिबन्धः भवति। भोजने अरुचिः जायते। भोजने इच्छायां किं भवति कि तन्निवृत्ति द्वारा धातु वैषम्य तन्मूल दुरित निवृत्ति द्वारा धातु वैषम्येन बुभुक्षायाः प्रतिबन्धकत्वं धातु वैषम्य। धातु वैषम्य मूलं दुरितं पापादिकं। तन्निवृत्ति द्वारा तस्य निवृत्त्यर्थं तस्य निवृत्तिद्वारेण तत्सिद्ध्यर्थानि वैद्यक कर्म विभाग शास्त्र इत्यादि अनुष्ठीयन्ते। तो न भोजन इच्छा सिद्ध्यर्थानि तानि। तेन बुभुक्षा प्रतिबद्धानाम् एव निवृत्तिर्भवति। भोजनस्य इच्छा सिद्ध्यर्थं बुभुक्षा में स्यात् इति कृत्वा वैद्ये औषधि सेवनं न भवति। कामन्तरेण भोजन सिद्ध्यर्थ यत्नः संभवात्। तां तस्याः इच्छायां विना भोजन सिद्ध्यर्थ यत्नः संभवात्। तत्र भोजन सिद्ध्यर्थं बुभुक्षायाः विना तत्र यत्नं न भविष्यति। किन्तु भोजने सत्येव देहस्थित बलपुष्ट्यादिकं भवेदिति तदर्थतया सत्यामपि भोजने इच्छायां धातु वैषम्यकृत रोग विशेषेण भोजन प्रवृत्ति प्रतिबद्धता प्रतिबंधक निवारणार्थानि तानि वैद्यकर्म विभाग शास्त्रोक्तानि उपायाः। स्पष्टं? धातु वैषम्य ये कृतादिषु अत्र एकः उदाहरणं भाष्ये क्वचित् लिखितं। तो बुभुक्षायाः यदि केवलं कृतयुगे जनाः ये संकल्पेन तृप्ताः भवन्ति स्म। प्रवृत्तिर्भवति तत् तस्य प्रतियोगी तृप्तिः तृप्त्यभावे बुभुक्षा जन्यते क्षुधा भवति। एवं बुभुक्षायाः तत्र प्रवृत्तिनिमित्तकं नास्ति। बुभुक्षायाः कृते किं भवति
भोजनसिद्ध्यर्थ यत्नात् सम्भवात् बुभुक्षायाः कृते भोजन ये वादिना किन्तु भोजने सति एव देहस्थित बलपुष्ट्यादिकं भवेदिति तदर्थया सत्यामपि भोजने इच्छायां धातुवैषम्यकृतरोगविशेषेण भोजन प्रवृत्तिः प्रतिबद्धता। तो प्रतिबंधक निवारणार्थानि तानि वैद्यकर्म विभाग शास्त्र इत्यादीनि तत्र प्रतिबंधक निवारणार्थानि सन्ति। स्वतः बुभुक्षायाः तत्र अन्यत्वं निवारणं न भवति। निवृत्ति प्रतिबन्धे स्वयं बुभुक्षा भविष्यति। तथा यागे कृते स्वर्गो भवेदिति स्वर्गार्थतया यागेच्छायां सत्यामपि आयास साध्य अनुसंधान प्रयुक्तेन आलस्येन याग प्रवृत्तिः प्रतिबध्यत। एवं यागे कृते स्वर्गो भवेदिति प्रवृत्ति प्रतिबध्यत। यथा दृष्टान्ते बुभुक्षायाः असति भोजने भोजनसिद्ध्यर्थं प्रवृत्तिः किं भवति प्रवृत्तिः प्रतिबध्यते। तद्वत् स्वर्गो यज्ञेन स्वर्गः भवेत् इति स्वर्गार्थतया यागेच्छायां सत्याम् आयास साध्यानुसन्धान प्रयुक्तेन तत्र बहु आयासः भवति यज्ञे। एक सप्ताह पर्यन्तं दीर्घसत्रं यज्ञम् अनुष्ठाय तदनन्तरं मृते सति स्वर्गे तु जीवन कश्चिदपि न गच्छति, प्रीत्यैव स्वर्गः भवति। तो तद्वत् तत्र पश्चात् भविष्यति इति आलस्य तत्र आयासबाहुल्यम् अनुसन्धाय तत्र आलस्येन यागप्रवृत्तिः प्रतिबध्यते। प्रतिबन्धकनिरासार्थ अन्यर्थवादश्रवणानि। प्रतिबन्धकनिरासार्थम् अर्थ निरासार्थ अन्य निरासार्थानि अर्थवादश्रवणानि। प्रतिबन्धकस्य निरसनाय भवति अर्थवादः। तत्र केवलम् अर्थवादश्रवणानि तत्र स्वर्गादिप्राप्तिफलं यावत् सम्पातम् इत्यादि अर्थवादश्रवणं तत् केवलं निरासार्थम्। यज्ञादि अनुष्ठाने यत् आलस्यादि याग प्रतिबन्धकाः सन्ति तेषां निरासाय भवति अर्थवादः। कथमेवं सति औषधस्यैवादितः पूर्वं बुभुक्षैव नासीत् इदानीं बुभुक्षा जायते इति व्यवहारः उपपद्यते। औषधिसेवात् इतः पूर्वं बुभुक्षा एव नासीत्। औषधि इत्यसेवनात् पूर्वं बुभुक्षा आसीत्। धातुवैषम्येन केनचित् दुरितेन तत्र प्रतियोगी मन्दाग्नि इत्यादि क्षुत् भोजनादौ प्रवृत्तिः नाभूत्। तत् चिकित्सायाः अनन्तरं पुनः बुभुक्षा जायते। बुभुक्षा पुरापि आसीत् पश्चादपि भविष्यति। भोजनादिभिः तद् वैद्यकर्म विभागशास्त्रादि उक्तेभ्यः अनुष्ठानेभ्यः तत्प्रतिबन्धकानाम् एव तावत् निवृत्तिर्भवति। बुभुक्षायाः कथित जनकत्वम् एतेषां नास्ति। पूर्वं भोजनाभावे देहस्थितिः नासीत् इदानीं बुभुक्षा जायते व्यवहारः उपपद्यते इत्यादि व्यवहारः कथम् उत्पद्यते न कथमपि उत्पद्यते इति निषेधः दीयते। पूर्वं भोजनाभावे देहस्थित्यादिकं न भवेदिति केवलं तदर्थतया एव भोजनम्। औषधसेवाद्यनन्तरं रोगनिवृत्त्या जाठराग्निप्राबल्यादिसद्भावात् क्षुद्रूपं दुःखमसह्यं ज्ञायतः तन्निवृत्त्यर्थतयापि भोजनेच्छया एताउ अग्निप्राबल्यादिसद्भावात् क्षुद्रूपं दुःखं भोजनेच्छा इति एतावता तथा व्यवहारः। अपराहेतुः अपरुषार्थत्वाद् इत्यस्य विविदिषायाः पुरुषेच्छा विषयत्वेन विविदिशन्ति इति शब्दतः प्रतीत्यभावात् इत्यर्थः। यद् विविदिषायाः पुरुषार्थत्वेन पुरुषेच्छा विषयत्वेन विविदिशन्ति इति शब्दतः
प्रतीत्यभावादित्यर्थः यद्वा अपुरुषार्थत्वादित्यस्य विविदिषायाः पुरुषार्थत्वेन पुरुष इच्छाविषयत्वेन विविदिशन्ति। यत्पुरुष यदि स्वतः विविदिषाया पुरुषार्थत्वं नापि भूत् नापि स्यात्, किन्तु विविदिषायाः पुरुषार्थत्वेन पुरुष इच्छाविषयत्वेन विविदिशन्ति इति शब्दतः प्रतीत्यभावादित्यर्थः। यद्वा यत्तु पूर्वपक्षव्यावर्तनाय यत्तु खलु इच्छाविषयत्वेन विषयत्वेन फलवाक्येषु निबद्धं तदेव कर्मणां फलत्वमनुवेति। फलवाक्येषु इच्छाविषयत्वेन यद् निबद्धं तदेव कर्मणां फलत्वेन अन्वेति, तदैव कर्मणां फलम्। लिङ्गादिभिर्विधिशब्दैः विधिलिङ्गैः कर्मणाम् इष्टसाधनत्वे प्रतीते तत् कर्मसाध्यम् अनिष्टं कर्मसाध्यम् इष्टं किमिति इष्ट विशेषाकांक्षायां यदिच्छाविषयत्वेन निमित्तविशेष्योपात्तं च तस्यैव तथात्वेन अन्वेतुं शक्यत्वात्। लिङ्गादिभिः विधिशब्दैः, अत्र विधिः विविदिशन्ति इति, अत्र विधिशब्दैः कर्मणाम् इष्टसाधनत्वे प्रतीते तत्कर्म साध्यम् इष्टं किम् इति इष्टविशेषाकांक्षायां यदि इच्छाविषयत्वेन निबद्धं विशिष्य उपात्तं च तस्यैव तथात्वेन अन्वेतुम् उचितत्वात्। इच्छाविषयत्वेन फलवाक्येषु निबद्धं तदेव यत् यत्तु पूर्वक्षवावर्तनं नास्ति, यत् फलवाक्येषु यद् निबद्धम् इच्छाविषयत्वेन तदेव कर्मणां फलत्वेन अन्वेति। तत् कथम् अन्वेति? विधिशब्दैः कर्मणाम् इष्टसाधनत्वे प्रतीते तत्कर्म साध्यम् इष्टं किम् इति इष्टविशेषाकांक्षायां यदिच्छाविषयत्वेन निबद्धं विशिष्य उपात्तं च तस्यैव तथैव तथात्वेन अन्वेतुम् उचितत्वात्। कर्मणां फलत्वेन कथम् अन्वेति इत्यस्य अस्मिन् हेतुः दीयते। अतएव स्वर्गकामादिवाक्येषु स्वर्गादिकम् एव फलम्। तत्र स्वर्गकामादिवाक्येषु न तु कामना स्वातन्त्र्येण पुरुषार्थः, न तु स्वर्ग एव तत्र पुरुषार्थः। स्वर्गकामो यजेत इत्यस्मिन् वाक्ये लिङ्गादिभिः यजेत इत्यस्मिन् यद् निबध्यं विशेष्य उपात्तं तदेव यद् विशिष्य इच्छाविषयत्वेन निबद्धं विशिष्य उपात्तं च तस्यैव तथात्वेन अन्वेतुम् उचितत्वात्। अर्थात् कर्मणां फलत्वेन अन्वेति। अतएव ये स्वर्गकामादिवाक्येषु स्वर्गादिकम् एव फलम्। अतएव च प्रतितिष्ठन्ति हवा एते य एता रात्रिरुपयन्ति इत्यादि अर्थवादि फलान् अन्वयस्थले प्रतिष्ठादीनां फलत्वप्रतीतये सनर्था सन् अर्थाध्याहारो अभ्युपेयते। इच्छा इति अध्याहार हवा एते उपयमन रात्र्या भवन्ति। जी सन् इति प्रत्ययः अत्र अध्याहारः एव इति अध्याहारः भवति। प्रतितिष्ठन्ति हवा एते रात्रि उपयन्ति तत् इत्य अर्थवादफलान्वयस्थले प्रतिष्ठादीनां प्रतितिष्ठन्ति। तो अत्र प्रतितिष्ठन्ति नाम प्रतिष्ठाशिषा सन् अध्याहारो अभ्युपेयते फलत्व प्रतीयते फलत्व प्रतीतये। अतः प्रतिष्ठा एव अत्र फलम्। प्रतिष्ठा एव अत्र फलं भवति। तो प्रतिष्ठायाः फलत्व प्रतीतये प्रतितिष्ठन्ति प्रतिष्ठादीनां फलत्व प्रतीतये प्रतिष्ठा एव अत्र फलम्। और प्रतितिष्ठन्ति
स्थातुम् इच्छा सिस्थासिषा अत्र सन् इत्यस्य सन् अर्थ अध्याहारः अभ्युपेयते। सनर्थ अध्याहारः सन् प्रत्यय अत्र नास्ति, तस्य अध्याहारमात्रं भवति। तत्र ये मन्ये किं भवति, प्रत्ययलोपे प्रत्ययलक्षणम् अभ्युपेयते। तत्र हि ये प्रतिष्ठन्ति प्रतिष्ठासन्ति प्रतिष्ठासन्ति एतारात्युः। अत्र ये क्वचित् उपयन्ति लिङ्गे भेदे क्वचित् लिङ्गर्थे लट् अपि भवति, लिङ्गर्थे लट् भवति, लिङ्गर्थे लोट् लोट् लेट् अत्र लट् उपयन्ति, लट् लकारः वर्तमाने लट्। तो प्रतितिष्ठन्ति हवा एते एता रात्रि उपयन्ति, तत्र हि ये प्रतितिष्ठन्ति इति स्थाने सनर्थस्य अध्याहारः कथं भविष्यति, प्रतितिष्ठासन्ति प्रतितिष्ठासन्ति प्रतिष्ठातुम् इच्छन्ति, प्रतितिष्ठासन्ति त एता रात्रि उपेयुः लिङ्ग आशीर् लिङ्ग लकारः। यत् तदोर्व्यत्यासेन सनर्थाध्याहारेण पूर्वमीमांसकैर्वाक्यार्थो दर्शितः। यत् और तत् इत्यस्य व्यत्यासेन वर्णव्यत्ययः भवति। षट्प्रकारव्यत्यासाः सन्ति। छन्दसि बहुलां व्यत्ययो बहुलं छन्दसि इति सूत्रं वर्तते। व्यत्ययो बहुलं छन्दसि अत्र यत् तद् इति अनयोः यत् स्थाने तत् तद् स्थाने यत् एक भवति। हिरण्यगर्भस्समवर्तताग्रे हिरण्यगर्भस्मवर्तताग्रे भूतस्य जातः सदाधार पृथिवी कस्मै देवाय हविषा विधेम। कस्मै इति स्थाने कस्मै इत्यस्य व्यत्यासः भवति। कस्मै देवाय हविषा विधेम, तस्मै देवाय हविषा। कस्मै इति प्रश्नं नास्ति, तस्मै देव। हिरण्यगर्भः समवर्त यः हिरण्यगर्भः अग्रे समवर्तत तस्मै देवाय हविषा विधेम। तत्र कस्मै इति प्रश्नं नास्ति। यत् तदोर्व्यत्यासः तद्वद् यत् तद् इति पदद्वयोर्व्यत्यासः। यत्तेन अश्वेन जिगमिषति असिना जिघांसति इत्यादि लौकिकवाक्ये अश्वेन जिगमिषति असिना जिघांसति इत्यादि लौकिकवाक्ये सन् प्रत्ययवाच्ये इच्छा विषयस्यैव फलत्वेन अनवयदृष्टेश्च न इच्छायाः फलत्व प्रतीत्यर्थं तद्विषये इच्छार्थो अध्याहर्तव्यः इत्याशयः। अत्र असिना जिघांसति जिघांसा और जिगमिषति इत्यादि वाक्ये इत्यादि लौकिक प्रयोगवत् लौकिक वाक्ये सन् प्रत्ययवाच्य इच्छा विषयस्यैव फलत्वेन तो तत्र गमनादिक्रियायाः और हननादिक्रियायाः क्रिया एव तत्र फलं भवति। अत्र फलत्वम् एकस्मिन् एव फलं किं प्रोक्तमासीत्, फलत्वेन फलवाक्येषु निबद्धं तदेव कर्मणां फलत्वेन अन्वेति। कर्म एव तत्र कर्मणां फलम् इति अन्वय। एतावता साधितम्। फलवती फलत्वप्रतीत्यर्थं तद्विषये इच्छार्थो अध्याहर्तव्य इत्याशयः। ये प्रोक्तं पुरा सनर्थाध्याहारो अभ्युपेते। सनर्थस्य अध्याहारः किमर्थं क्रियते, यतो हि क्रिया एव फलत्वं, क्रियायाम् एव फलम् अन्वितं वर्तते। अतएव सन् इति पद सनर्थस्य अध्याहारः इति युक्तिम् आह
अच्छा, तस्मात् कर्मणां यावत् ज्ञानोदयम् अनुष्ठेयत्वात् प्रथमं धर्मविचारः तदनन्तरं ब्रह्मविचार इति युक्तिम् आह। तो कर्मणां यावत् ज्ञानोदयम् अनुष्ठेयत्वम्, एतावता किं साधितं, कर्मणां यावत् ज्ञानोदयं तावत् अनुष्ठेयत्वं, तद् यावत् विविदिषायाः उत्पत्तिः। यद् मूलश्रुतिः किं कथयति, मूलश्रुतिः न कर्मणा न प्रजया न धनेन नहीं तमेतं वेदानुवचनेन न कर्मणा न विज्ञाय प्रजया ब्राह्मणा धनेन विविदिशन्ति। त्यागेनैकेन मुक्तः। तो कर्मणा किं यज्ञेन कर्मणा, यज्ञेन दानेन कर्मणा अनाशकेन, अनाशकं वे व्रत उपवासादिभिः दानेन तपसा अनाशकेन ह्यः ब्राह्मणा विविदिशन्ति। तो अत्र विविदिषाफलं नास्ति, अत्र ज्ञानमेव फलम्, ज्ञानं फलं भवति। न तु ज्ञानस्य इच्छा। हाँ, तत्र विविदिषा फलं कथं नास्ति प्रोक्तं, ज्ञानस्य विविदिषायाः स्वातन्त्र्येण इच्छायाः पुरुषार्थाभावात्, इच्छा पुरुषार्थः न भवति, इच्छा मात्रं पुरुषार्थः न भवति। इच्छा पुरुषार्थः न भवति। तो अत्र शुभेच्छा इत्यादौ अतिव्याप्तिः स्यात् चेत् तत्र शुभेच्छादि ज्ञानस्य शुभेच्छादि भूमिकायाः शुभेच्छाया अपि स्वातन्त्र्येण पुरुषार्थः नास्ति। तत्र शोभने या इच्छा भवति, तत्र शुभ इति भवति तुरीयगा भूमिः, तस्यां भूमिकायां पर्यवसेयत्वात् एव शुभेच्छायाः अपि पुरुषार्थत्वं, स्वातन्त्र्येण न। तो अत्र कर्मणि एव चिकीर्षायाः अन्वयः भवति, अत एव सन्। स्पष्टं जातम्? ननु अयं मुक्तो उक्तक्रमः क्रमनियमो नोपपद्यते। अत्र वादी धर्मविचार तदनन्तरं ब्रह्मविचार इति युक्तम्। धर्मविचारानन्तरम् एव ब्रह्मविचारः स्यात्। तो अत इति पठ्यताम्, अतः कर्मणां मूलं पठ्यताम्। अतः कर्मणां ब्रह्मबोधसाधनानां विचारस्य अनन्तरं ब्रह्मबोधकशास्त्रारम्भः समुचितः। ननु कर्मब्रह्मविचारयोः क्रमनियमः कथम् उपपद्यते? कर्तृक्यत्यादिति चेत् न कर्तृक्यम् इह आधारदर्शपूर्णमासवत् अंगांगित्वेन न पंचपर्यायवत् एकांगी अनेकांगत्वेन वा गोदोहनादिवत् अधिकारान्तरप्रयुक्तम् उपजीवित्वेन वा गोदोहनादिवत् फलैक्येन वा भवति। अत्र आदौ कर्मणां ब्रह्मबोधसाधनानां विचारस्य अनन्तरं, कर्मणां ब्रह्मबोधसाधनानां विचारस्य अनन्तरं ब्रह्मबोधकशास्त्रारम्भः। कर्मणां विचारशास्त्रस्य तत्र क्रमनियमः कथम् उत्पद्यते इति चेत्, कर्तृक्यात् इति चेत् कर्मनियमः क्रमनियमः तत् कथं भवति? अत्र अस्माकं मते तु विचारे क्रमनियमः वरं स्यात्, किन्तु समाधिषु सत्सु विवेकवैराग्यादिषु सत्सु धर्मज्ञानात् पूर्वं पश्चाच्च ब्रह्म जिज्ञासितुं शक्यः। कथम्? अस्माकं शाङ्करभाष्ये एवं लिखितम्। अत्र कर्मब्रह्मविचारयोः क्रमनियमः कथं भवति? तत्र यदि कर्तृक्यादिति चेत् क्रमनियमः कथम् उत्पद्यते? कर्तृक्यादिति चेत् न कर्तृक्यं यः आधार कर्तृक्यम् अत्र हेतु एकेन येन कर्ता यः अनुष्ठातु यः धर्मविचारं करोति तेनैव
ब्रह्मविचारः करणीयम्। अतः ब्रह्मविचार धर्मविचारयोः एक एव कर्ता इति हेतुकेन क्रमनियमः स्यात् चेत् न कर्तृक्यम् इह आधार किम् आधार ननु अयं क्रमनियमः नोपपद्यते। वादी अत्र प्रत्यवस्थितः अयं क्रमनियमः नोपपद्यते। एककर्तृकाणां बहूनां कर्मणाम् एकेन कर्ता युगपदनुष्ठातुम् अशक्यानाम् अनुष्ठानार्थं क्रमापेक्षायां सत्यां श्रुत्यर्थादिभिः क्रमविशेषो नियम्येत। किन्तु नात्र विचारयोः कर्तृक्यम् अस्ति। यदि कश्चित् यज्ञादि प्रसंगे कर्मणां किं कर्तुरीप्सिततमं कर्म कर्मणाम् एकेन कर्त्रा कामानय भिक्षाम् अटगाञ्चानय एकेन कर्त्रा भिक्षानयन और गोचारणादि भिक्षाटनं गोचारणादि कर्म उभयोः एक एव कर्ता वर्तते। कर्तृक्यम् कर्तृकाणां बहूनां कर्मणाम् एकेन कर्त्रा युगपदनुष्ठातुम् अशक्यानां तत्र युगपदनुष्ठानम् एक एव स भिक्षाम् अटित्वा तथा कर्म किं गामानयिष्यति गामानीत्वा भिक्षाटनं करिष्यति युगपदनुष्ठानं न भविष्यति न शक्यते। क्रमापेक्षायां सत्यां श्रुत्यर्थादिभिः क्रमविशेषो नियम्येत। तो तत्र एवं सति क्रमविशेषः कश्चित् नियमः स्यात् यदि ईदृशी स्थितिः नात्र विचारयोः कर्तृक्यम् अस्ति। तत्र विचारे सति मीमांसाद्वयोः उभयोः पूजित विचारयोः कर्तृक्यं नास्ति। कथं नास्ति? तत्प्रयोजकानाम् अंगांगी भावादीनाम् अभावात्। किन्तु यागस्वर्गवत् कर्मज्ञानयोर्यज्ञादिश्रुत्यवगतं करणफलभावमत्रास्ति चित्तशुद्धिद्वारकम्। यागस्वर्गवत् कर्मज्ञानयोर्यज्ञादिश्रुति अवगतं यज्ञादिश्रुतिः यज्ञादिरेव धर्म न यज्ञादिश्रुतिः स्वर्गकामो यजेत इत्यादि स्वर्गकामः स्वर्गकामो यजेत यज्ञादिश्रुतिवत् इत्यादि वाक्या वर्तते। श्रुति अवगतं करणफलभाव मात्रम् अस्ति चित्तशुद्धिद्वारकम्। अत्र चित्तशुद्धिद्वारा किं भवति? करणफलभावम्। चित्तशुद्धिम् अस्ति तत् प्रयोजकानाम् अंगांगी भावादीनाम् अभावात्। प्रयोजकानां ब्रह्मविचार धर्मविचार ब्रह्मविचारयोः प्रयोजकानाम् अंगांगी भावः नास्ति। अत्र प्रयोजकः भवति स्वर्गकामः यजेत्, तत्र प्रयोजकः भवति ब्रह्मविचारे तो उभयोः प्रयोजकानाम् अंगांगी भावः नास्ति। अतएव स्वर्गवत् यागस्वर्गवत् कर्मज्ञानयोर् यज्ञादिश्रुत्यवगतं करणफलभावमात्रम् अस्ति चित्तशुद्धिद्वारकम्। कर्मणः चित्तशुद्धिरेव तावत् सम्पादनीयं, तावदेव फलं भवति। तो कर्मणः चित्तशुद्ध ततश्च जन्मान्तरानुष्ठितकर्मभिः शुद्धचित्तस्य विरक्तस्य मोक्षोर्विचारे प्रवृत्तिः कर्मानुष्ठानापेक्षा न भवत्येव। ततश्च जन्मांतर अनुष्ठित कर्मभिः शुद्धचित्तस्य विरक्तस्य मोक्षो विचारे कर्मानुष्ठानापेक्षा न भवति।
न हि द्वारसिद्धौ सत्यामपि फलसंयुक्तं कर्म यावत् फलोदयम् अनुष्ठेयम्। द्वार चित्तशुद्धि। न हि द्वारसिद्धौ सत्यामपि फलसंयुक्तं कर्म यावत् फलोदयम् अनुष्ठेयम्। स्पष्टम्? यदि द्वारसिद्धौ सत्यामपि पूर्वमेव कर्मानुष्ठानात् पूर्वमेव चित्तशुद्धिरूप चित्तशुद्धि द्वारः पूर्वमेव सम्प्राप्तं जन्मान्तरीय अनुष्ठितेभ्यः कर्मभ्यः तत् फलसंयुक्तं कर्म यावत् फलोदयम् अनुष्ठेयम्। अत्र श्रीचरणः अत्र कर्मानुष्ठानम् अपि अस्ति, तत् ब्रह्मज्ञानमपि अस्ति, ब्रह्मविचारमपि अस्ति। तत्र ब्रह्मविचारः कर्मानुष्ठानस्य क्रमः नास्ति। मूले क्रमनियमः आक्षिप्यते वादिभिः। कर्मविचार अथ इत्यनेन कर्मविचारानन्तरं ब्रह्मविचार, अर्थात् ब्रह्मजिज्ञासा इत्यस्मिन् सूत्रे कर्मविचारानन्तरं ब्रह्मजिज्ञासा। अत्र अनेन असौ प्रत्याक्षेपति तत् कथम् उत्पद्यते? वादिना कथ्यते कर्तृक्यात्। न कर्तृक्यं येन कर्मानुष्ठानं क्रियते तस्तेनैव ब्रह्मविचारः क्रियते। कर्मणाम् अनुष्ठाता ब्रह्मविचारस्य एकः खलु, एकः खलु, एक एव। यदि चैत्राः स्वर्गार्थं यज्ञं कुर्यात्, मैत्राः आत्मज्ञानार्थं ब्रह्मजिज्ञासां कुर्यात्, तर्हि तु नास्ति एव पौर्वापर्यं क्रमनियमः। क्रम एव नास्ति, नियमः तारतम्यः न सिद्ध्यते इति चेत् कर्तृक्यम् इह आधार दर्शपूर्णमासवत् अंगांगित्वेन वा अत्र क्रमनियमः कीदृशं, कर्तृक्यम् अपि ईदृशं वर्तते। दर्शपूर्णमासवत् अंगांगित्वेन वा पंचप्रियाजवत् एकांगिप्रयुक्तेन अंगत्वेन वा गोदोहनादिवत् अधिकारान्तरप्रयुक्त उपजीवित्वेन वा षड्यागवत् फलैक्येन वा भवति। अत्र कर्तृक्यं कथं भवति? कर्मविचारयोः क्रमनियमः न युक्तः इति। कर्तृक्यात् तत्र कर्तृक्य क्रमनियमे बाधकः कर्तृक्यं हेतुः, क्रमनियमे हेतुः कर्तृक्यम् अत्र निरसितम्। ननु इति एतावता स्पष्टं जातं। न हि द्वारसिद्धौ सत्यामपि, द्वारसिद्धि चित्तशुद्धि द्वारेण यद्भवति तत्र द्वारसिद्धि यदि चित्तशुद्ध्यर्थं कर्मानुष्ठानं पूर्वमेव शुद्धचित्तं, तर्हि फलसंयुक्तं कर्म यावत् फलोदयम् अनुष्ठेयम्। यदि द्वारशुद्धचित्तेन यदि कस्यचित् चित्तं शुद्धं, तर्हि कर्मानुष्ठानं न करणीयम् इति नास्ति नियमः। तर्हि अपि कर्मानुष्ठानं कुर्यात् एव। तत्र अनुष्ठेयं कृत्वपूर्वसंयुक्तस्य अपि अवहननस्य यावत् तुषविमोकरूपद्वारसिद्धिपर्यन्तम् एवानुष्ठानादिति इत्याशयेन आक्षेपति। यत्र आक्षेपवादी प्रत्याक्षेपति द्वारसिद्धिः कृत्वपूर्वम् कृत्वपूर्वसंयुक्तं किं संयुक्तस्य अपि अवहननस्य व्रीहीणाम् अवहननं भवति, तो तस्य फलं किं? तुषविमोकः। तो तुषविमोकः रूपद्वारसिद्धिपर्यन्तम् अवहननं द्वारः, तुषविमोकः फलम्। तावत् एव अनुष्ठानादि इत्याशयेन आक्षेपति। ननु फलकरणभावे कर्तृक्यम् अस्ति, तेन चित्तशुद्ध्यर्थं कर्मानुष्ठानार्थं धर्मविचारः कृतः, येन तेनैव पुरुषेण उपासनारूप ज्ञानलाभार्थं ब्रह्मविचारस्यापि कर्तव्यात् आशंकते कर्तृक्यात् इति।
उत्तरां देवयज्ञामाशास्त इत्यादि मंत्र वर्णावगत फलकरणकर्मयोरिव ज्ञानकर्मणोः कर्तृत्वाधिष्ठान पुरुषैक्यमात्रं न कर्तृकारकैक्यम्। इदानीं कर्तृैक्यं किम्? उत्तरां देवयज्ञाम् आशास्त इत्यादि मंत्रवर्ण अवगत फलकरण कर्मयोरिव अत्र फलकर्मणोरिव ज्ञानकर्मणोः कर्तृत्वाधिष्ठान पुरुषैक्यमात्रं न कर्तृकारकैक्यम्। स्पष्टं भवति न वा? अत्र उत्तरां देवयाज्ञाम् आशास्त इत्यादि अस्मिन् मंत्रे करणकर्मयोरिव ज्ञानकर्मणोः कर्तृत्वाधिष्ठान पुरुषैक्यमात्रं न कर्तृकारक ऐक्यं कर्तृकारकैक्यम् अत्र नास्ति। कथं नास्ति? तत्प्रयोजकरूपाभावात्। अत्र कश्चित् कर्तृकारक ऐक्यरूप कश्चित् अनयोः ऐक्यप्रयोजकः नास्ति। प्रयोगांगकर्तृैक्यं हि प्रयोगैक्ये सति तदंतर्गत पदार्थानां भवति। प्रयोगैक्ये सति तत्र प्रयोजकरूपस्य अभावः कथं? प्रयोगांगकर्तृैक्यं हि प्रयोगैक्ये सति तदंतर्गत पदार्थानां भवति। यदि एक प्रयोगस्य ऐक्ये सति प्रयोगांतर्गतानां पदार्थानाम् एव प्रयोगांगकर्तृैक्यं भवति। एक प्रयोगांतर गतिश्च अंगप्रधानत्वेन वा एक प्रधान सिद्ध्यर्था अनेकांगत्वेन वा अधिकृताधिकारेण वा एकफल साधनत्वेन अनुष्ठेयानां भवति। एक प्रधान सिद्ध्यर्थ अंगत्वेन वा किं तदंतर्गत पदार्थानाम् एव भवति प्रयोगांगकर्तृैक्यम्। एक प्रयोगांतर गतिश्च अंग प्रधानत्वेन वा एक प्रधान सिद्ध्यर्थ अनेकांगत्वेन वा अधिकृताधिकारेण वा अस्य हेतुः प्रयोगांगकर्तृैक्ये हेतवः दीयन्ते। हेतुः एक प्रयोगांतर गतिश्च अंग प्रत्ययेन वा अंगप्रधानत्वेन भवति। एक प्रधान सिद्ध्यर्थ अनेकांगत्वेन वा भवति। अधिकृत अधिकारेण वा भवति। अधिकृत अधिकारेण वा एकफल साधनत्वेन वा अनुष्ठेयानां भवति। एक प्रयोगांगकर्तृैक्यं कथं? एक प्रयोगांतर गतिः कथं भवति? एभ्यः एक प्रधान सिद्ध्यार्थने अधिकृता अधिकारेण वा एकफल साधनत्वेन वा भवति। न तेषाम् अन्यतमं यः रूपं श्रुत्यादि प्रमाणैर्लभ्यते। एतेषां पूर्वोक्तानां रूपं श्रुत्यादि प्रमाणैः न लभ्यते। अतो न युक्तोऽयं क्रमनियम इति परिहरति। ये क्रमनियम पक्षे अतो न युक्तोऽयं क्रमनियम इति परिहरति न कर्तृैक्यम्। ये क्रमनियमः वादिना यत् आक्षिप्तं क्रमनियमः न उपपद्यते। तो कथं न उपपद्यते? क्रमनियमः परिहरति न कर्तृैक्यम्। कर्तृैक्यात् इति चेत् कर्तृैक्यात् क्रमनियमः न उपपद्यते इति चेत् न कर्तृैक्यम् इह आधार पूर्णमासादिवत् तत्र दर्श पूर्णमास इत्यादिवत् अंगांगित्वेन ये प्रयोगांगकर्तृैक्यं कथं भवति? अंतर कथं भवति? एक अंग प्रधानत्वेन एक प्रयोगे कर्तुः ऐक्यम् अर्थात कर्तृैक्यं नाम कर्ता एक एव कर्ता। कर्तुः ऐक्यं कथं भवति? तत्र अंगप्रधानत्वेन द्वितीयः एक प्रधान सिद्ध्यार्थेन तृतीयः एक प्रधान सिद्ध्यार्थ एकांगत्वेन
प्रधानत्वेन अंगप्रधानत्वेन विकांगत्वेन अधिकृताधिकरणेन एकफलसाधनत्वेन वा अनुष्ठेयानां कर्मणां प्रयोगांग कर्तृक्यं भवति। तो येषां श्रीचरणः जी न अत्र उत्तरां वेदविद्यायाम् आशास्त अत्र अवलोक्यताम् उत्तरां कर्तृक्यादिति चेत् कर्तृक्यादिति चेत् वादिना प्रोक्तं न ये अस्य प्रत्युत्तरे कर्तृक्यात् यदि कर्म ब्रह्मविचारयोः क्रमनियमः नौपपद्यते इति चेत् तन्न तो कर्तृक्यं कथं भवति इति मीमांसायाः दृष्टान्तं दत्वा प्रयोगांग कर्तृक्यं कथं भवति प्रयोगांग कर्तृक्यं कतिविधाः कस्मिन् अर्थे भवति तत्सर्वम् एतावता प्रतिपादितं। न कर्तृक्यम् इति ननु क्रमाकांक्षाजनक कर्तृक्यप्रयोजकैक प्रयोगान्तर्गतिः अंगांगित्वादि न एव एकफल साधन अनेक प्रधानान्वय अनेकांगत्वेन प्रधान तदांगत्वेन च भवति। ये पुरा किं प्रोक्तम् एवं अन्यतमं यः रूपं श्रुत्यादि प्रमाणैर् न लभ्यते अतो न उक्तोऽयं क्रमणीयो युवादि प्रत्याक्षिपते। ननु तस्य पूर्वपक्षः उत्तरपक्षः अत्र वर्तते ननु क्रमाकांक्षजन्य जनक कर्तृक्य प्रयोजनैक प्रयोगान्तर्गतिः क्रमाकांक्षा यत्र क्रमाकांक्षायाः जनकत्वं यत्र कर्तृक्य प्रयोजकः तत् एक प्रयोगान्तर्गतिः यत् भवति यत् एक प्रयोगान्तर्गतिः पुरा यत् प्रोक्तं कथं भवति अंगप्रधानत्वेन और सिद्धार्थ एक प्रधान सिद्धार्थेन अधिकृताधिकरणेन एकफल साधनत्वेन वा तद्यद् भवति प्रयोगांग ऐक्यकर्तृत्व प्रयोगांग कर्तृक्यं यत् भवति तत् तत् अंग तस्य अंतर्गतिः अंगांगित्वादि न एव एकफल साधन अनेक प्रधानान्वय अन्वय अनेकांगत्वेन अन्वय अनेकांगत्वेन प्रधान तदंगांगत्वेन च भवति। ये ननु अस्य उत्तरः न कर्तृक्यं किन्तु क्रमाकांक्षा यद् भवति तस्य जनकः कर्तृक्यम् एभ्यः कारणेभ्यः भवति। अतएव मुख्यक्रमेण वा अंगानां तदर्थत्वात् इत्यधिकरणे अस्मिन् अधिकरणे मुख्यक्रमेण वा अंगानां ये तदर्थत्वात् अस्मिन् अधिकरणे दार्शिकयोः पुरोडाश सान्नाय्ययोः प्रयाज शेषाविधारणे क्रमश्चिन्तितः दार्शिक दर्शपूर्णमासयोः पुरोडाश सान्नाय्ययोः प्रयाज शेषाविधारणे क्रमश्चिन्तितः प्रकृत्या कृतकालानाम् इत्याधिकरणे सोमांगभूत सवनीय इष्ट्यंगानां प्रोक्षणादीनां साक्षात् सोमांगानां प्रचरणीय होमादीनां च चिन्तितः। एतावता ये क्रम नियम पक्षे ये प्रत्यवस्थिताः तेषां मतं प्रतिपादितम्। अग्रे सिद्धान्ती सत्यं तयोरुपलक्षणमङ्गाङ्गित्वाद्युपन्यासः यद्वा एकाङ्गिप्रयुक्त अनेकाङ्गत्वेन वा इत्यनेन तयोरपि संग्रहः तेन तत्र एकशब्देन एकफलसाधनत्वं विवक्षितम् इत्यादि उदाहरण संग्रहः। अंगांगानामपि अंगिप्रयुक्तत्वम् अस्ति इति द्वितीयोदाहरण संग्रहः। उदाहरणे एकांगी प्रयुक्तान् एकांगत्वेन एव इति संग्रहः।
एकशब्देन एकफलसाधनत्वं विवक्षितम् इत्यादि उदाहरणसङ्ग्रहः। अंगांगानाम् अपि अंगिप्रयुक्तत्वम् अस्ति इति द्वितीय उदाहरणसङ्ग्रहः। अंगस्य य अंगः तस्यापि अंगिप्रयुक्तत्वे तत्र प्रयोगांगकर्तृक्यम् एवं साधितम्। अंगिप्रयुक्तम् इह साक्षात् परंपरया वा प्रधानभूतयागादिगत फलसाधनत्वरूप आपादनात्मकं तदनुग्राहकत्वं तद विवक्षितम्। अतो अपूर्व प्रयुक्ता धर्मा न यजि प्रयुक्ता इति सप्तमाद्ये व्यवस्थापितत्वात् असंभवः। अंगी शब्देन ये अस्य मूलं पठ्यताम्। पंचप्रियाजक गोदोहन गोदोहनाधिकरण गोदोहनादिवद् अधिकारान्तरम् अधिकारान्तर उपजीवित्वेन वा षड्यागवत् फलैकेन वा भवति। षड्यागवत् फलैकेन वा भवति। तथा त्वे यदि विचारयोः श्रुत्यादि प्रमाणं यदि षड्यागवत् फलैक्येन स्यात् चेत् विचारयोः श्रुत्यादि प्रामाण्यं नोपलभ्यते। कर्मविचारयोः विचारस्य धर्मविचारस्य च ब्रह्मविचारस्य च श्रुत्यादि प्रमाणं न उपलभ्यते। अतः कर्मब्रह्मविचारयोः क्रमनियमो न युक्त इति। यदि श्रुत्यादि प्रमाणं न संभवति तदा खलु तथात्वं स्यात्। तदात्मं स्यात् विद्यां च अविद्यां च यस्तद्वेदोभयगुं सहन्तेन इति ब्रह्मवित् पुण्यकृत्य सत्येन लभ्यस्तपसा केश आत्मा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्य इत्यम् ज्ञानकर्मसमुच्चयवादिनी श्रुतिः उपलभ्यते। यत् प्रोक्तं श्रुत्यादि प्रमाणं यन्न भवति विचारयो श्रुत्यादि प्रमाणं नोपलभ्यते। श्रुतयः प्रस्तूयन्ते। लभ्यस्तपसा केश आत्मा तस्य किञ्चित् पूर्वं यत् सिद्धान्तपर्यन्तं वादिनः क्रमनियमः न युक्ता इति वादिना इति पूर्वपक्षः। ततः कर्मज्ञानयोर्मोक्षैकफलत्वात् तद्विचारयोरपि क्रमनियमो युक्तः। यद्यपि अक्षरग्रहणमात्रपर्यवसायित्वम् अध्ययन विधेः तथापि विचारयोर्न प्रवृत्य संभवः। सांगाध्ययनेन आपातता पदार्थमात्र प्रतीतेः तदनु ब्रह्मस्थूलोपासन ज्योतिष्ठोमादि विधायकानां वाक्यानां सूक्ष्मोपासनभूत दहरादि विद्या विधायकानां च परस्पर विरोधाभासं पश्यन् तद्विचारे पुरुषार्थांगी पुरुषस्वयमेव प्रवर्तते। ततो न अनिबन्धनो विचारः न श्रोतव्या च न अनुबन्धनो विचारः। एतावता क्रमनियमः न युक्तः इति पक्षः निरस्तः। गोदोहनादिवत् ये मूलम् अस्य किञ्चित् शिवार्गमणिदीपिका यत् येन अपूर्वप्रयुक्ता इति सप्तमाद्ये व्यवस्थापितत्वाद् असम्भवः। अंगिशब्देन प्रधानजन्य अपूर्वविवक्षायाम् आग्नेयादि यागांगस्य व्रीहादेरङ्गम् अवहननादिकम् आग्नेयाद्यपूर्व प्रयुक्तम् इति तत्संग्रहेऽपि यावत्या वाचा कामयेत तावत्या दीक्षणीयायाम् अनुब्रूयात्। या मन्द्रं प्रापणीयायां मन्द्रतरम् आतिथ्यायाम् इत्यादिना यावत्या वाचा कामये तावत्या दीक्षणीयाम् अनुब्रूयात्। मन्द्रं प्रायणीयायां मन्द्रतरम्
आतिथ्यायाम इत्यादि ये वाचा तार मंद्र मंद्रतर इत्यादि तेषु प्रायणीय आतिथ्या इत्यादि यज्ञेषु तवाचा यावत्या वाचा कामये तावत्याद ईक्षणीयायाम अनुभूयात्। तो इत्यादिना विहितम दीक्षणीया तावत्या दीक्षणीया दीक्षणीया दीक्षणीय अवाङ्नियमादिकं दीक्षणीया वाङ्नियमादिकं दीक्षणीयादि अवान्तर पूर्व प्रयुक्तम न सोमा पूर्व प्रयुक्तम इति नवमे व्यवस्थापितत्वात् तदसंग्रह इति शंकाया नावकाशः। यतः गोदोहनादिवत् अधिकारांतर प्रयुक्त उपजीवित्वेन वा षड्यागत्व फलैक्येन वा संभवति तथा त्वे किं न संभवति पंचयाजवत् एकांगी प्रयुक्त अनेकांगत्वेन एकांगी प्रयुक्त अनेकांगत्वेन वा तत्र एकांगी प्रयुक्त अनेकांगत्व पक्षः अत्र प्रयोगैक्य पक्षः तदनन्तरम् अंगांगी पक्षः ये पूरा ये मनुष्य कति पक्षाः सन्ति ये वावा इत्यनेन एक प्रधान अंग एक प्रयोगांतर गति अंग प्रधानत्वेन एक प्रधान अनेकांगत्वेन अधिकृताधिकारेण एकफल साधनत्वेन वा तत्र एकैकं कृत्वा तत्सर येषां पक्षः निरस्यते। तो न सोमा पूर्व प्रयुक्तम इति नवमे व्यवस्थापितत्वात् नवमे अध्याये एव तदसंग्रह इति शंकाया नावकाशः ननु अंगांगित्वं न प्रयोगैक्येन कर्तृक्ये प्रयोजनम् अंगांगित्वं प्रयोगैक्येन कर्तृक्ये प्रयोजकं न भवति अंगांगित्व भावः तत्र वैमृध पौर्णमास्योर असति अपि अंगांगित्वे प्रयोग भेदेन कर्तृभेदात् तत्र अंगांगित्वे सति अपि प्रयोग भेदे कर्तृभेदात् अर्थात तत्र कर्तृक्यं नास्ति नाना कर्तृकत्वं तत्रापि वैमृध पौर्णमास्योर अपि भवति अतएव द्वितीयम् अपि न प्रयोजकम् द्वितीयम् आसीत् अंगांगित्व हेतुः कर्तृक्ये यत् अंगांगित्वं प्रोक्तं तद् उदाहरणेन निरस्तम्। वैमृधस्य पौर्णमासिक प्रयाजानां च वैमृधस्य सन्नाय्य यागांगानां च वैमृधस्य पौर्णमासिक अंगांगी क्रमणादीनां च सति अपि एकांगी प्रयुक्त अनेकांगत्वे प्रयोग भेदेन कर्तृभेदात् अत्र द्वितीयम् अंगांगे भेदेन अंगांगे भेदस्य प्रयोगैक्येन कर्तृक्ये प्रयोजकत्वं निरस्तं। द्वितीयम् अपि अत्र निरस्तं वैमृधादि यज्ञानाम् अनुष्ठानेन कर्तृभेदात् प्रयोगभेदेन कर्तृभेदः भवति। तृतीयम् अपि न प्रयोजकम्। तृतीयं किम् आसीत्? अधिकृताधिकार तृतीयमपि न प्रयोजकम् इष्ट सोमयो प्रयोग भेदेन कर्तृभेदात् तथा हि दार्शपौर्णमासिकम् अपां प्रणयनमाश्रित्य गोदोहनेन पशुकामस्य इति पशुफलाय विधीयमानं गोदोहनं जीवन स्वर्ग कामना रूपाधिकार अंतरेण दर्शपूर्णमास प्रयुक्तिम् उपजीवति। दर्शपूर्णमासानुष्ठानाभावे तदीयस्य अपां प्रणयनस्य आश्रयस्य अभावेन प्रणीयमानानाम् अपाम् आधारतया चमसस्थाने गोदोहन निवेशना संभवात्। अत्र कर्तृभेदः यत्र कर्तृक्यं कथम् अनेन कथं निरसितं यत् प्रणीयमानानां दर्शपूर्णमासानुष्ठानाभावे तदीयस्थानां प्रणयनस्य आश्रयस्य अभावेन प्रणीयमानानाम् अपाम् आधारतया चमसस्थाने गोदोहन निवेशना संभवात् तथा सोमोऽपि
तत् युक्तिम् उपजीवति। दर्शपूर्णमासाभ्याम् इष्ट्वा सोमेन यजेत इति दर्शपूर्णमासानन्तर कर्तव्यतया विहितस्य सोमयागस्य तदनुष्ठानाभावे अनुष्ठानासंभवात्। दर्शपूर्णमासाभावे अभावे सोमस्य सोमयागस्य अनुष्ठानासंभवात्। चतुर्थम् अपि न प्रयोजकम्। ये चतुर्थः किमासीत्? दार्श कर्तृभेदात् प्रयोगभेदेन कर्तृभेदात् दर्श त्रिक पौर्णमासी त्रिकयो चातुर्मास्य पर्वणां राजसूयान्तर्गत इष्टिपशुसोमानां च सति अपि एकफलसाधनत्वे प्रयोगभेदेन कर्तृभेदात् इति चेत् उच्यते। अंगांगित्वाद् अन्यतमरूप सद्भाव एव कर्तृक्यं भवति। अंगांगित्वे अपि कर्तृक्यं भवति, किंतु कदानीं भवति? यदानीं अंगांगित्वादि अन्यतम रूप सद्भाव एव कर्तृक्यं भवति, नान्यथा। न अन्यथा एवं अंगांगित्वाद् अंगांगित्वादीनाम् इह कर्तृक्य प्रयोजकत्वं विवक्षितम्। अंगांगित्वादि अन्यतम रूप अभावेन विचारयोः कर्तृक्याभावोपादने तस्यैव उपयोगात्। अंगांगित्वादीनाम् अन्यतम रूपस्य अभावे विचारयो ब्रह्मविचार धर्मविचारयोः कर्तृक्य अभावोपपादने तत्र एक एव कर्तृक्य अभाव उपपादने तस्य एव उपयोगात्। स्पष्टं जातम्? अंगांगित्वादि अन्यतम रूपस्य अत्र अभाव विचारद्वये मीमांसा ब्रह्मविचार धर्मविचार पक्षे विचारयोः अंगांगित्वादि अन्यतम रूपः तत्र नास्ति। धर्मविचारस्य ब्रह्मविचारस्य अंगांगित्वं नास्ति, न च ब्रह्मविचारस्य धर्मविचारस्य अंगांगित्वं वर्तते। अतएव कर्तृक्य अभावोपपादने तस्यैव उपयोगात्। तादृशं तु प्रयोजकत्वम् अंगांगित्वादौ अस्त्येव प्रयोजकत्वं वर्तते। यत्तु नास्ति अंगांगित्वात् इत्यादौ असति कर्तृक्यं भवति एव इति एवं रूपं प्रयोजकत्वं तदिह न विवक्षितं। यादृशं प्रयोजकत्वं तत्र अंगांगित्वादौ यत् कर्तृक्यं भवति तादृशम् अत्र न विवक्षितं। तादृशः कर्तृक्यरूपम् अत्र तस्य उपयोगः अत्र नास्ति, अनुपयोगात्। अतो नोक्तदोषावकाशः। तो अंगांगित्वादि अन्यतम रूपसत्वस्य एव कर्तृक्यं भवति इति सत्यम्। इहापि तदन्यतम रूपमस्ति। उक्तं हि प्राक् कर्मज्ञानयोरंगांगितया मोक्षोपयोगित्वं यथा व्रीहिप्रोक्षणम् इत्यादि भाष्येण। व्रीहिप्रोक्षणम् इत्यादि भाष्येण कर्मज्ञानयोरंगांगितया मोक्षो योगित्वम्। अत्र यदि चित्तशुद्धिद्वार पक्षं विहाय यदि एवं भवति तथा व्रीहिप्रोक्षणम् इत्यादि भाष्येण। तथा च कर्मज्ञानसिद्ध्यर्थयोः ब्रह्मविचारयोः प्रधान तदंगांगिरूपत्वम् एकांगी प्रयुक्त अनेकांगत्वेन वा इत्यनेन संगृहीतं कर्तृक्यप्रयोजकम् अस्ति इत्याशंक्याः तथात्वम्। तो एवं तस्य ईदृशस्य कर्तृक्यम् अत्र अनुपयुक्तः, अत्र न विवक्षितम्। एवं रूपं प्रयोजकत्वम् अत्र न विवक्षितम्। अतः नोक्तदोषावकाशः। अंगांगित्वाद् अन्यतमरूपसत्वस्य एककर्तृक्यं भवति इति अंगांगित्वादि अन्यतमरूपसत्व एव कर्तृक्यम्। इदानीं कर्तृक्यम् अनेन समतानुसारेण परिभाषितं। कर्तृक्यं किं भवति? अंगांगित्वाद् अन्यतमरूपसत्वं। सत्यम् इहापि अन्यतमरूपम् अस्ति। उक्तञ्च अन्यतमरूपं तु इहापि वर्तते। अंगांगित्वात् अन्यतमरूपत्वम् अस्ति। उक्तं हि प्राक् कर्मज्ञानयोरंगांगितया मोक्षोपयोगित्वम्।
यथा व्रीहि प्रोक्षणम् इत्यादि भाष्येण। तथा च कर्म कर्म ब्रह्म ज्ञान सिद्ध्यर्थयोः कर्म ब्रह्म विचारयोः अपि प्रधान तदंगांगी रूपम एकांगी प्रयुक्त अनेकांगत्वेन वा इत्यनेन संगृहीतं कर्तृक्य प्रयोजकम् अस्ति इत्याशंक्याः तथात्व इति। एकांगी प्रयुक्तेन अंगत्वेन अंगत्वेन अंग अंग अंगत्वेन वा इत्यनेन संगृहीतं यत् कर्तृक्य प्रयोजकं तत् अस्ति इत्याशंक्याः तथात्वे। कृष्णन महाभाग तथात्वे विचारयोः श्रुत्यादि प्रमाणं नोपलभ्यते। यदि षड्भाव षड्यागवत् फलैक्यम् अत्र भवति, फलैक्येन कर्तृक्यं यदि भवति तो तथात्वे विचारयोः श्रुत्यादि प्रमाणं नोपलभ्यते। अस्य विचारे तथात्वे विचारयोः तथात्वे एवं सति विचारयोः श्रुत्यादि प्रमाणं नोपलभ्यते। कर्मज्ञानयोरंगांगित्वेपि न विचारयोरंगांगित्वादि अंगांगित्वादि अन्यतम रूपसत्वे प्रमाणम् अस्ति। कर्मज्ञानयोरंगांगित्वेपि कर्म ज्ञानयोरंगांगित्वेपि न विचारयो अंगांगित्वे कर्मस्य कर्मज्ञान समुच्चये पक्षेपि कर्मज्ञानयोरंगांगित्वेपि ब्रह्म विचार कर्म विचारयोः अंगांगित्वात् अन्यतम रूपसत्वे कश्चित् श्रुति प्रमाणं नास्ति। अध्ययन विधेयर अर्थज्ञान फलकत्व पक्षे प्रागदर्शिते विचारयोर अध्ययनांगत्वेन तस्य अक्षरावाप्ति फलकत्व पक्षे प्रदर्शयिष्यमाणे तयोः स्वतंत्रत्वेन च कर्मज्ञानांगत्वाभावात् कर्मज्ञानांगत्वाभावादिति भावः प्रमाणं कथं नास्ति। विचारयो अंगांगित्वादि सत्वे अंगांगित्वादि अन्यतम रूप सत्वे प्रमाणं कथं नास्ति। तो उदाहरणं दीयते। अध्ययन विधेयर अर्थज्ञान फलकत्व पक्षे अध्ययन विधि स्वाध्यायोऽधीतव्यः। अत्र अर्थज्ञान फलकत्व पक्षे प्रदर्शिते विचारयोः अध्ययनांगत्वेन तस्य अक्षरावाप्ति फलकत्व पक्षे एकः पक्षः अर्थज्ञान फलकत्व पक्षः अध्ययनस्य अर्थज्ञान फलपक्षः, द्वितीयः विचारयोरध्ययनांगत्वेन तस्य अक्षरावाप्ति फलकत्व पक्षे विचार अध्ययनस्य विचार अध्ययनांगत्वेन विचारयोः अक्षरावाप्ति फलकत्व पक्षे प्रदर्श्यमाणे ततो स्वतंत्रत्वेन अग्रे वक्ष्यति स्वतंत्रत्वेन च कर्मज्ञानांगत्वाभावात् इति भावः। कर्मज्ञानयोः स्वतंत्रत्वेन कर्मज्ञानयोः कर्मज्ञानांगत्वाभावः कस्य अध्ययनस्य स्वाध्यायस्य। तो इति आक्षेपं तावता पूर्वपक्षः आक्षेपं संहरति। तत इति ततः कर्म ब्रह्म विचारयो क्रमनियमो न युक्ता। ननु विचारयोः क्रमाकांक्षा जनक कर्तृक्य प्रयोजके अंगांगित्वादौ प्रमाणानां नास्तीत्याक्षेप समाधानार्थं तत्र प्रमाणास्तित्वं प्रतिज्ञाय ज्ञानकर्मणयोः समुच्चये प्रमाणम् उपन्यस्यते। कथमेतत् संगच्छते। कर्म पुरा प्रोक्तं तथात्वे विचारयोः श्रुत्यादि प्रमाणं नोपलभ्यते। तो पुरा बहुधा प्रोक्तं विचारयोः क्रमाकांक्षा जनक कर्तृक्य प्रयोजने अंगांगित्वौ प्रमाणानां नास्ति इत्याक्षेप समाधानार्थं तत्र प्रमाण अस्तित्वं प्रतिज्ञाय ज्ञानकर्मणयोः कर्मणोः समुच्चये प्रमाणम् उपन्यस्यते। कथमेतत् संगच्छते। कथञ्च इदानीं
ततः कर्म ब्रह्म विचारयो क्रम नियमो न युक्ता इति यदि श्रुत्यादि प्रमाणं न संभवति तदा खलु तथात्वं स्यात्। यदि तत् वादिना यत् प्रोक्तं तथात्वे श्रुति प्रमाणं न उपलभ्यते, यदि श्रुति प्रमाणं न लभ्यते तदा खलु तथात्वं स्यात्, किन्तु अस्ति एव श्रुति प्रमाणम्, अस्ति एव श्रुति प्रमाणं विचारयोः क्रमनियमे श्रुति प्रमाणम् अस्ति एव। तो इतः अग्रे श्वः अध्येष्यामः। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमृगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। नारायण प्रणमामि। नारायण। श्री राम।